अथ चतुर्थोऽध्यायः। नारद उवाच एवं वृतः शतधृतिर्हिरण्यकशिपोरथ प्रादात्तत्तपसा प्रीतो वरांस्तस्य सुदुर्लभान्। ब्रह्मोवाच ताते मे दुर्लभाः पुंसां यान् वृणीषे वरान् मम तथापि वितराम्यङ्गवरान् यदपि दुर्लभान्। ततो जगाम भगवानमोघानुग्रहो विभुः पूजितो सुरवर्येण स्तूयमानः प्रजेश्वरैः। एवं लब्धवरो दैत्यो बिभ्रद्धेममयं वपुः भगवत्यकरोद्वेषं भ्रातुर्वधमनुस्मरन् स विजित्य दिशः सर्वा लोकांश्चत्रीन् महासुरः देवासुरमनुष्येन्द्रान् गन्धर्वगरुडोरगान् सिद्धचारणविद्याध्रान् ऋषीन् पितृपतीन् मनून् यक्षरक्षः पिशाचेशान् प्रेतभूतपतीनथ सर्वसत्त्वपतिं जित्वा वशमानीय विश्वजित् जहारलोकपालानां स्थानानि सह तेजसा देवोद्यानश्रियाजुष्टमध्यास्ते स्म त्रिविष्टपम्। महेन्द्रभवनं साक्षान् निर्मितं विश्वकर्मणा त्रैलोक्यलक्ष्म्या यतनमध्युवासाखिलर्धिमत् यत्र विद्रुमसोपाना महामारकता भुवः यत्र स्फाटिककुड्यानि वैदुर्यस्तम्भपङ्क्तयः यत्र चित्रवितानानि पद्मरागासनानि च पयः फेननिभाशय्या मुक्ता दामपरिच्छदाः कूजद्भिर्नूपुरैर्देव्यः शब्दयन्त्य इतस्ततः रत्नस्थलीषु पश्यन्ति सुदतिः सुन्दरं मुखम्। तस्मिन् महेन्द्रभवने महाबलो महामना निर्जितलोक एकराट् रेमेऽभिवन्द्याङ्घ्रियुगः सुरादिभिः प्रतापितैरुर्जितचण्डशासनः तमङ्गमत्तं मधुनोरुगन्धिना विवृत्तताम्राक्षमशेषधिष्ण्यपाः उपासतोपायनपाणिभिर्विना त्रिभिस्तपो योगबलौजसां पदम् जगुर्महेन्द्रासनमोजसा स्थितं विश्वावसुस्तुम्बुरुरस्मदादयः गन्धर्वसिद्धा ऋषयोस्तु वन्मुहुर्विद्याधरा अप्सरसश्च पाण्डव स एव वर्णाश्रमिभिः क्रतुभिर्भूरि दक्षिणैः युज्यमानो हविर्भागा न गृहीत् स्वेन तेजसा अकृष्टपच्या तस्यासीत् सप्तद्वीपवती मही तथा कामदुघाद्यौस्तु नानाश्चर्यपदं नभः रत्नाकराश्च रत्नौघांस्तत्पत्न्यश्चोहुरूर्मिभिः क्षारसिधुघृतक्षौद्रदधिक्षीरामृतोदकाः शैलाद्रोणिभिराक्रीडं सर्वर्तुषु गुणान्द्रुमाः दधारलोकपालानामेक एव पृथग्गुणान् स इत्थं निर्जितकः कुबेकराड्विषयान् प्रियान् यथोपजोषं भुञ्जानो नातृप्यदजितेन्द्रियः एवमैश्वर्यमत्तस्य द्रुप्तस्योच्छास्त्रवर्तिनः कालो महान् व्यतीयाय ब्रह्मशापमुपेयुषः तस्योग्रदण्डसंविघ्नाः सर्वे लोकाः सपालकाः अन्यत्रालब्धशरणाः शरणं ययुरच्युतं तस्यै नमोऽस्तु काष्ठायै यत्रात्मा हरिरीश्वरः यद्गत्वा न निवर्तन्ते शान्ताः सन्न्यासिनो मलाः इति ते संयतात्मानः समाहितधियो मलाः उपतस्थुर्हृषीकेशं विनिद्रावायुभोजनाः तेषामाविरभुद्वाणी अरूपा मेघनिस्वना सन्नादयन्ति ककुभः साधूनाम भयङ्करी मा भैष्टविबुधश्रेष्ठा सर्वेषां भद्रमस्तु वः मद्दर्शनं हि भूतानां सर्वश्रेयोपपत्तये ज्ञातमेतस्य दौरात्म्यं दैतेयापसदस्य च तस्य शान्तिं करिष्यामि कालं तावत् प्रतीक्षत। यदा देवेषु वेदेषु गोषु विप्रेषु साधुषु धर्मे मयि च विद्वेषः स वा आशु विनश्यति निर्वैराय प्रशान्ताय स्वसुताय महात्मने प्रहरादाय यदा द्रुह्येद्धनिष्येऽपि वरोर्जितं। नारद उवाच इत्युक्ता लोकगुरुणा तं प्रणम्य दिवौकसः न्यवर्तन्त गतोद्वेगा मेनिरेचासुरं हतं तस्य दैत्यपतेः पुत्राश्चत्वारः परमाद्भुताः प्रहरादो भून्महास्तेषां गुणैर्महदुपासकः ब्रह्मण्यः शीलसम्पन्नः सत्यसन्धो जितेन्द्रियः आत्मवत्सर्वभूतानामेकः प्रियसुहृत्तमः दासवत्सन्नतार्याङ्घ्रिः पितृवद्दीनवत्सलः भ्रातृवत्सदृशे स्निग्धो गुरुष्वीश्वरभावनः विद्यार्थरूपजन्माढ्यो मानस्तम्भविवर्जितः नोद्विग्नचित्तो व्यसनेषु निःस्पृहः श्रुतेषु दृष्टेषु गुणेष्वस्तुदृक् दान्तेन्द्रियप्राणशरीरधिः सदा प्रशान्तकामो रहितासुरोऽसुरः यस्मिन् महद्गुणा राजन् गृह्यन्ते कविभिर्मुहुः
न तेऽधुनापि धीयन्ते यथा भगवतीश्वरे यं साधुगाथा सदसि रिपवोऽपि सुरा नृप प्रतिमानं प्रकुर्वन्ति किमुतान्ये भवादृशाः गुणैरलमसङ्ख्येयैर्माहात्म्यं तस्य सूच्यते वासुदेवे भगवति यस्य नैसर्गिकी रतिः न्यस्तक्रीडनको बालो जडवत्तन्मनस्तया कृष्णग्रहगृहीतात्मा न वेद जगदीदृशम् आसीनः पर्यटन्नश्नन् शयानः प्रपिबन् ब्रुवन् नानुसन्धत्त एतानि गोविन्दपरिरम्भितः क्वचिद्रुदति वैकुण्ठचिन्ता शबलचेतनः क्वचिद्धसति तच्चिन्ताह्लाद उद्गायति क्वचित् नदति क्वचिदुत्कण्ठो विलज्जो नृत्यति क्वचित् तद्भावनायुक्तस्तन्मयोऽनुचकारः क्वचिदुत्पुलकस्तूष्णिमास्ते संस्पर्शनिर्वृतः अस्पन्दप्रणयानन्दसलिलामीलिते क्षणः स उत्तमश्लोकपदारविन्दयोर्निषेवया किञ्चन सङ्गलब्धया तन्वन्परां निर्वृतिमात्मनो मुहुर्दुःसङ्गदीनान्यमनःशमं व्यधात् तस्मिन् महाभागवते महाभागे महात्मनि हिरण्यकशिपुराजन्नकरोदघमात्मजे युधिष्ठिर उवाच देवर्ष एतदिच्छामो वेदितुं तव सुव्रत यदात्मजाय शुद्धाय पिता दात्साधवे ह्यघम् पुत्रान् विप्रतिकूलान् स्वान् पितरः पुत्रवत्सलाः उपालभन्ते शिक्षार्थं नैवाघमपरो यथा किमुतानुवशान् साधूंस्तादृशान् गुरुदेवतान् एतत् कौतूहलं ब्रह्मन्नस्माकं विधमप्रभो पितुः पुत्राय यद्वेषो मरणाय प्रयोजितः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादचरिते चतुर्थोऽध्यायः।